दशमस्कन्धः अथ षट्त्रिंशोऽध्यायः 26 chapter रागं कापि। श्रीशुक उवाच एवं विधानि कर्माणि गोपाः कृष्णस्य वीक्ष्यते अतद्वीर्यविदः प्रोचुः समभ्येत्य सुविस्मिताः बालकस्य यदेतानि कर्माणि अद्यत्पुत्राणि वै कथमर्हत्यसौ जन्म ग्रामेषु आत्मजुगुप्सितम् यः सप्ताहायनो बालः करेणैकेन लीलया कथं बिभ्रद्गिरिवरं पुष्करं गजराडिव तोकेन नीलिताक्षेण पूतनाया भोजसः पीतस्तनसः प्राणैः कालेनेव वयस्तनोः इन्द्रतो अदशयानस्य मास्यस्य चरणावुदक अनो अपतद्विपर्यस्तम् उदगः प्रपदाहतम् एकः यन आसीनः क्रियमाणो विहाय सा दैत्येन यस्त्रिणावर्तम् महन् कण्ठग्रहातुरम् क्वचिद् हैयङ्गवैस्तन् फैन्ये मात्राबद्धगुलूकले गच्छन् अर्जुनयोर्मध्ये बाहुभ्याम् तावपातयत् वने सञ्चारय वत्सात् अन्तु कामम्बकं दोर्भ्या मुखतो हरिमपाटयत् वत्सेषु वत्सरूपेण प्रविशन्तं जिगांसया हत्वा न्यपातयत्तेन कपित्तानि च लीलया हत्वा रासपदैतेयं दत्कन्दुंश्च वनान्विदः चक्रे दालवनं क्षेमं परिपक्वफलान्वितं प्रलम्बं धातयित्वोग्रं बलेन बलशालिना अमोचयद्रजपशून् गोपांश्चारण्यवन्नितः आशीविषमाहीन्द्रं दमित्वा विमदं हृदात् प्रसख्योद्वास्य यमुना चक्रेसौ निर्विशोदका दुस्त्यजश्च अनुरागोऽस्मिन् सर्वेषां नो व्रजौकसा नन्दते तनयेऽस्मासु तस्याप्यौत्पत्तिकः कथं क्व सप्ताहायनो बालः क्व महाविधारणं ततो नो जायते शङ्का व्रजनाथात्मजे नन्द उवाच श्रूयतामेव चो गोपा ये तु शङ्का जवोर्भके केनं कुमारमुद्दिश्य गर्गो मे यदुवाचः वर्णास्त्रय किलास्यासन् शुक्लो रक्तस्तथा पीतः इदानीं कृष्णतां गतः रागयं वसुदेवस्य क्वचिज्जातः तवात्मजः वासुदेव इति श्रीमान् अभिज्ञा सम्प्रचक्षते बहूनि सन्ति नामानि रूपाणि च सुप्रस्यते गुणकर्मानुरूपाणि तान्यहं वेद नो जनाः एष वस्वेय आधास्यत् गोपगोकुलनन्दनः अनेन सर्वदुर्गानि यूयं मञ्जस्तरिष्यत पुराणेन व्रजपते साधवोदस्य पीडिताः अराजके रक्ष्यमाणाः जिज्ञुर्दस्यो समेतिताः य एतस्मिन् महाभागाः प्रीतिं कुर्वन्ति मानवाः नारयो अभिभवन्त्येतान् विष्णुपक्षानि वासुराः तस्मानन्दकुमारोऽयं नारायणगुणैः श्रिया कीर्त्यानुभवेन तत्कर्मसु न विस्मयः इत्यद्धावां समादिश्य गर्गे ये च स्वगृहं गते मन्ये नारायणस्य अंशं कृष्णम् अक्लिष्टकारिणम् इति नन्दवचः श्रुत्वा गर्गगीतं विदूकसः दृष्टस्तुतानुभावास्ते कृष्णस्य अमिततेजसः उदितानन्दमानज्जुः कृष्णं च गतविस्मयाः
देवे वर्षद यज्ञ विप्लवरुषा वज्रागाश्पपर्शा निलैः सेदत्पाल पशुस्त्री आत्मशरणं दृष्ट्वानुकम्प्युत्स्मयन् उत्पाट्यैककरेण शैलममलात् लीलाचिलीन्द्रं यथा बिभ्रद्गोष्ठमपान्महेन्द्रं मदभित् प्रियानन्दो गवाम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे षड्विंशोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।